प्रणम्य शीर्षा देवम् गौरीपुत्रम् विनायकं भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादश नामानि त्रिसन्ध्यं या पठेन्नः न च तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेर गणपति स्तोत्रम् षड्भिन् मासं फलम् लभेत् संवत्सरेण सिद्धिम् लभते मात्र संशया अष्टभ्यो ब्राह्मणभिच्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्री गणेश श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् धूम्रवर्णम् तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननं द्वादश नामानि त्रिसन्ध्यं या पठिन्नरः न च तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद् गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मणभिश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारद पुराणे गणेश श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादश नामानि त्रिसन्ध्यं या पठेन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेर गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात संशया अष्टभ्यो ब्राह्मणभिच्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारदपुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव च सप्तं विघ्नराजेन्द्रम् धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पठेन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद् गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मभिश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारद पुराणे गणेश श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थ प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पथेन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरम् प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद् स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मातृ संशया अष्टभ्यो ब्राह्मणभिश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणशस्य प्रसादता इति श्रीनारद पुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ शिर्षा देवम् गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तम् द्वितीयकम् तृतीयम् कृष्णपिङ्गाक्षम् गजवक्रम् चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठम् विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् धूम्रवर्णम् तथाष्टकम् नवमम् भालचन्द्रं भाल च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पठिन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मातृ संशया अष्टभ्यो ब्राह्मणभिश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारद पुराणे गणेश श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् धुन्द्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पठिन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद् स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मणभ्य लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणश्यस्य प्रसादता इति श्रीनारद पुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पथेन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रम् षड्भिन् मासं फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मातृ संशया अष्टभ्यो ब्राह्मणभिच्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् श्री श्रीगणस्य प्रसादता इति श्री गणेश श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव सप्तं सप्तम् धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननं द्वादश नामानि त्रिसन्ध्यं या पथेन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेर गणपति स्तोत्रम् षड्भिन् मासम् फलम लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मभिश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारद पुराणे गणेश श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शीर्षा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव चं सप्तम् विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पथेन्नः न च तस्य सर्वसिद्धीकरम् प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेर गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मणभिच्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारदपुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रम् चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव च सप्तं विघ्नराजेन्द्रम् धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशम् तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पठिन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मणभिश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारद पुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव चं सप्तम् विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पथेन्नः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मणभिच्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारदपुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननं द्वादश नामानि त्रिसन्ध्यं या पठिन्नः न च तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेर गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात संशया अष्टभ्यो ब्राह्मणभिश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् श्री श्रीगणस्य प्रसादता इति श्रीनारद पुराणे गणेश श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पथेन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद् गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मणभिश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणशस्य प्रसादता इति श्री प्रसाद श्रीनारदपुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रम् चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादश नामानि त्रिसन्ध्यं या पठिन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेर गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात संशया अष्टभ्यो ब्राह्मणभिश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् श्री श्रीगणस्य प्रसादता इति श्री गणेश श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् धुन्द्रवर्णं तथाष्टकम् नवमम् भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पठिन्नः न च तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद् गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संश्रया अष्टभ्यो ब्राह्मणभिच्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणशस्य प्रसादता इति श्रीनारद पुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननं द्वादश नामानि त्रिसन्ध्यं या पठेन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेर् स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मणभिच्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणशस्य प्रसादता इति श्री प्रसाद श्रीनारदपुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् धूम्रवर्णम् तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पठिन्नः न च तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मणभ्य लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणशस्य प्रसादता इति श्रीनारद पुराणे गणेश श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थ प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादश नामानि त्रिसन्ध्यं या पठेन्नरः न च तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेर गणपति स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण च लभते मात्र संशया अष्टभ्यो ब्राह्मणभिच्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारदपुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव च सप्तं विघ्नराजेन्द्रम् धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पठिन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरम् प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् जपेद् स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मात्र संशया अष्टभ्यो ब्राह्मणभ्य लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणस्य प्रसादता इति श्रीनारद पुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्रम् चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव चम् सप्तम् विघ्नराजेन्द्रम् धूम्रवर्णं तथाष्टकम् नवमं भालचन्द्रं च दशमम् तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश नामानि त्रिसन्ध्यं या पठेन्नः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राण मोक्षार्थी लभते गतिम् स्तोत्रम् षड्भिन् मासम् फलम् लभेत् संवत्सरेण सिद्धिम् च लभते मातृ संशया अष्टभ्यो ब्राह्मणभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वः श्रीगणशस्य प्रसादता इति श्रीनारद पुराणे सङ्कटनाशन श्रीगणेशस्तोत्रम् सम्पूर्णम् श्री स्वामी समर्थ